अस्य श्री ललिता कवच स्तवरत्न मंत्रस्य आनंद भैरव ऋषि अमृत विराट छंदः श्री महात्रिपुर सुंदरी ललिता परांबा देवता ऐं भीजं ह्रीं शक्तिः श्रीं कीलकं श्री ललिताम्बा प्रसाद सिद्ध्यर्थे श्री ललिता कवच स्तवरत्न मंत्र जपे विनियोगः ॐ ऐं अंगुष्टाभ्यां नमः ह्रीं तर्जनीभ्यां नमः श्रीं मध्यमाभ्यां नमः श्रीं अनामिकाभ्यां नमः ह्रीं कनिष्ठिकाभ्यां नमः ऐं करतलकरपृष्ठाभ्यां नमः ह्रीं हृदयाय नमः ऐं शिरसे स्वाहा श्रीं शिखायै वौषट् ऐं ह्रीं श्रीं कवचाय हुं श्रीं ह्रीं ऐं नेत्रत्रयाय वौषट् ह्रीं ऐं श्रीं अस्त्राय पट् भूर्भुवः सुवरोमिति दिग्बन्धः ध्यानम् श्रीविद्यां परिपूर्णमेरुशिखरे बिन्दुत्रिकोणे स्थिता वागीशादि समस्तभूतजननीं हंसे शिवकारके कामाक्षीं करुणारसार्णवमयीं कामेश्वराङ्कस्थितां कान्तां चिन्मयकामकोटिनिलयां श्रीब्रह्मविद्यां भजे ककारा पातु शीर्षं मे एकारा पातु पालकम् ईकारा चक्षुषि पातु श्रोत्रे रक्षेतलकारकः ह्रीङ्कारा पातु नासाग्रं वक्त्रं वाग्भवसंज्ञकः हकारा पातु कण्ठा मे सकारा स्कन्ददेशकं गकारो हृदयं पातु हकारो जठरं तथा नकारो नाभिदेशन्तु ह्रीङ्कारा पातु गुह्यकां कामकोटः सदा पातु कटिदेशं ममैव तु सकारा पातु चोरु मे ककारा पातु जानुनी नकारा पातु जङ्घे मे ह्रीङ्कारा पातु कुल्पको शक्तिकूटं सदा पातु पादो रक्षतु सर्वदा मूलमन्त्रकृतं चैतत् कवचं यो पठे नरः प्रत्यकं नियता प्रातः तस्य लोकावशं वदाः इति श्रीब्रह्मदेवकृतं ललितामूलमन्त्रकवचं सम्पूर्णम्। अस्य श्री ललिता कवच स्तवरत्न मंत्रस्य आनंद भैरव ऋषि अमृत विराट छंदः श्री महात्रिपुर सुंदरी ललिता परांबा देवता ऐं भीजं ह्रीं शक्तिः श्रीं कीलकम् श्री ललिताम्बा प्रसाद सिद्ध्यर्थे श्री ललिता कवच स्तवरत्न मंत्र जपे विनियोगः ॐ ऐं अंगुष्टाभ्यां नमः ह्रीं तर्जनीभ्यां नमः श्रीं मध्यमाभ्यां नमः श्रीं अनामिकाभ्यां नमः ह्रीं कनिष्ठिकाभ्यां नमः ऐं
करतलकर पृष्ठाभ्यां नमः ह्रीं हृदयाय नमः ऐं शिरसे स्वाहा श्रीं शिखायै वौषट् ऐं ह्रीं श्रीं कवचाय हुं श्रीं ह्रीं ऐं नेत्रत्रयाय वौषट् ह्रीं ऐं श्रीमस्त्राय पट् भूर्भुवः सुवरोमिति दिग्बन्धः ध्यानम् श्रीविद्यां परिपूर्णमेरुशिखरे बिन्दुत्रिकोणे स्थितां वागीशादिसमस्तभूतजननीं हंसे शिवकारके कामाक्षीं करुणारसार्णवमयीं कामेश्वराङ्कस्थितां कान्तां चिन्मयकामकोटिनिलयां श्रीब्रह्मविद्यां भजे ककारा पातु शीर्षं मे एकारा पातु पालकम् ईकारा चक्षुषि पातु श्रोत्रे रक्षेतलकारकः ह्रीङ्कारा पातु नासाग्रं वक्त्रं वाग्भवसंज्ञकः हकारा पातु कण्ठा मे सकारा स्कन्ददेशकं गकारो हृदयं पातु हकारो जठरं तथा नकारो नाभिदेशन्तु ह्रीङ्कारा पातु गुह्यकां कामकोटः सदा पातु कटिदेशं ममैव तु सकारा पातु चोरु मे ककारा पातु जानुनी नकारा पातु जङ्घे मे ह्रीङ्कारा पातु कुल्पको शक्तिकूटं सदा पातु पादौ रक्षतु सर्वदा मूलमन्त्रकृतं चैतत् कवचं यो पठे नरः प्रत्यकं नियतः प्रातः तस्य लोकावशं वदाः इति श्रीब्रह्मदेवकृतं ललितामूलमन्त्रकवचं सम्पूर्णम्। अस्य श्रीललिताकवच स्तवरत्नमन्त्रस्य आनन्दभैरवर्षिः अमृतविराट्छन्दः श्रीमहात्रिपुरसुन्दरी ललिता पराम्बदेवता ऐं बीजं ह्रीं शक्तिः श्रीं कीलकम् श्रीललिताम्बाप्रसादसिद्ध्यर्थे श्रीललिताकवच स्तवरत्नमन्त्रजपे विनियोगः। ॐ ऐं अङ्गुष्ठाभ्यां नमः ह्रीं तर्जनीभ्यां नमः श्रीं मध्यमाभ्यां नमः श्रीमनामिकाभ्यां नमः ह्रीं कनिष्ठिकाभ्यां नमः ऐं करतलकरपृष्ठाभ्यां नमः ह्रीं हृदयाय नमः ऐं शिरसे स्वाहा श्रीं शिखायै वौषट् ऐं ह्रीं श्रीं कवचाय हुं श्रीं ह्रीं ऐं नेत्रत्रयाय वौषट् ह्रीं ऐं श्रीमस्त्राय पट् भूर्भुवः सुवरोमिति दिग्बन्धः। ध्यानम् श्रीविद्यां परिपूर्णमेरुशिखरे बिन्दुत्रिकोणे स्थितां वागीशादिसमस्तभूतजननीं हंसे शिवकारके कामाक्षीं करुणारसार्णवमयीं कामेश्वराङ्कस्थितां कान्तां
चिन्मय काम कोटि निलया श्री ब्रह्म विद्यां भजे। ककारा पातु शीर्षं मे, एकारा पातु पालकं, ईकारा चक्षुषि पातु श्रोत्रे रक्षेतलकारकः, ह्रीङ्कारा पातु नासाग्रं, वक्त्रं वाग्भवसंज्ञकः, हकारा पातु कंठा मे, सकारा स्कंददेशकं, गकारो हृदयं पातु हकारो जठरं तथा नकारो नाभिदेशन्तु। ह्रीङ्कारा पातु गुह्यका कामकोटः सदा पातु कटिदेशं ममैवतु। सकारा पातु चोरु मे, ककारा पातु जानुनी, नकारा पातु जंघे मे, ह्रीङ्कारा पातु कुल्पको, शक्तिकूटं सदा पातु पादो रक्षतु सर्वदा। मूलमन्त्रकृतं चैतत् कवचं यो पठे नरः, प्रत्यकं नियता प्रातः तस्य लोकावशं वदाः। इति श्री ब्रह्मदेवकृतं ललिता मूलमन्त्रकवचं सम्पूर्णम्। अस्य श्री ललिता कवच स्तवरत्न मन्त्रस्य आनन्द भैरव ऋषिः, अमृत विराट छन्दः, श्री महात्रिपुर सुंदरी ललिता पराम्बा देवता। ऐं भीजं ह्रीं शक्तिः श्रीं कीलकं, श्रीललिताम्बा प्रसाद सिद्ध्यर्थे, श्रीललिता कवच स्तवरत्न मंत्र जपे विनियोगः। ॐ ऐं अंगुष्टाभ्यां नमः, ह्रीं तर्जनीभ्यां नमः, श्रीं मध्यमाभ्यां नमः, श्रीं अनामिकाभ्यां नमः, ह्रीं कनिष्ठिकाभ्यां नमः, ऐं करतलकरपृष्ठाभ्यां नमः, ह्रीं हृदयाय नमः, ऐं शिरसे स्वाहा, श्रीं शिखायै वौषट्, ऐं ह्रीं श्रीं कवचाय हुं, श्रीं ह्रीं ऐं नेत्रत्रयाय वौषट्, ह्रीं ऐं श्रीमस्त्राय पट, भूर्भुवः सुवरोमिति दिग्बन्धः। ध्यानम् श्रीविद्यां परिपूर्णमेरुशिखरे बिन्दुत्रिकोणे स्थिता, वागीशादि समस्तभूतजननीं हंसे शिवकारके। कामाक्षीं करुणारसार्णवमयीं कामेश्वराङ्कस्थितां, कान्तां चिन्मय कामकोटिनिलयां श्री ब्रह्म विद्यां भजे। ककारा पातु शीर्षं मे, एकारा पातु पालकं, ईकारा चक्षुषि पातु श्रोत्रे रक्षेतलकारकः, ह्रीङ्कारा पातु नासाग्रं, वक्त्रं वाग्भवसंज्ञकः, हकारा पातु कंठा मे, सकारा स्कंददेशकं, गकारो हृदयं पातु हकारो जठरं तथा नकारो नाभिदेशन्तु। ह्रीङ्कारा पातु गुह्यका कामकोटः सदा पातु कटिदेशं ममैवतु। सकारा पातु चोरु मे,
कखारा पातु जानुनी नकारा पातु जंघे में ह्रींकारा पातु कुल्पगो शक्ति कूटम सदा पातु पादो रक्षतु सर्वदा मूल मंत्र कृतम चैतत कवचम यो पठे नरः प्रत्यकम् नियता प्रातः तस्य लोकावशं वदाः इति श्री ब्रह्मदेवकृतं ललितामूलमन्त्रकवचं सम्पूर्णम्। अस्य श्री ललिता कवच स्तवरत्न मंत्रस्य आनंद भैरव ऋषि अमृत विराट छंदः श्री महात्रिपुर सुंदरी ललिता परांबा देवता ऐं भीजं ह्रीं शक्तिः श्रीं कीलकम् श्रीललिताम्बा प्रसाद सिद्ध्यर्थे श्रीललिता कवच स्तवरत्न मंत्र जपे विनियोगः। ॐ ऐं अंगुष्ठाभ्यां नमः ह्रीं तर्जनीभ्यां नमः श्रीं मध्यमाभ्यां नमः श्रीं अनामिकाभ्यां नमः ह्रीं कनिष्ठिकाभ्यां नमः ऐं करतलकरपृष्ठाभ्यां नमः ह्रीं हृदयाय नमः ऐं शिरसे स्वाहा श्रीं शिखायै वौषट् ऐं ह्रीं श्रीं कवचाय हुं श्रीं ह्रीं ऐं नेत्रत्रयाय वौषट् ह्रीं ऐं श्रीमस्त्राय पट भूर्भुवः सुवरोमिति दिग्बन्धः। ध्यानम् श्रीविद्यां परिपूर्णमेरुशिखरे बिन्दुत्रिकोणे स्थिता वागीशादि समस्तभूतजननीं हंसे शिवकारके कामाक्षीं करुणारसार्णवमयीं कामेश्वराङ्कस्थितां कान्तां चिन्मयकामकोटिनिलयां श्रीब्रह्मविद्यां भजे। ककारा पातु शीर्षं मे एकारा पातु पालकम् ईकारा चक्षुषि पातु श्रोत्रे रक्षेतलकारकः ह्रींकारा पातु नासाग्रं वक्त्रं वाग्भवसंज्ञकः हकारा पातु कंठा मे सकारा स्कंददेशकं गकारो हृदयं पातु हकारो जठरं तथा नकारो नाभिदेशन्तु ह्रींकारा पातु गुह्यकाम् कामकोटः सदा पातु कटिदेशं ममैव तु सकारा पातु चोरु मे ककारा पातु जानुनी नकारा पातु जंघे मे ह्रींकारा पातु कुल्पगो शक्तिकूटं सदा पातु पादो रक्षतु सर्वदा मूलमंत्रकृतं चैतत् कवचं यो पठे नरः प्रत्यकं नियता प्रातः तस्य लोकावशं वदाः इति श्री ब्रह्मदेवकृतं ललितामूलमन्त्रकवचं सम्पूर्णम्। अस्य श्री ललिता कवच स्तवरत्न मंत्रस्य आनंद भैरव ऋषि
अमृत विराट छंदः श्री महात्रिपुर सुंदरी ललिता पराम्बा देवता ऐं भीजं ह्रीं शक्तिः श्रीं कीलकं श्री ललिताम्बा प्रसाद सिद्ध्यर्थे श्री ललिता कवच स्तवरत्न मंत्र जपे विनियोगः ॐ ऐं अंगुष्टाभ्यां नमः ह्रीं तर्जनीभ्यां नमः श्रीं मध्यमाभ्यां नमः श्रीं अनामिकाभ्यां नमः ह्रीं कनिष्ठिकाभ्यां नमः ऐं करतलकरपृष्ठाभ्यां नमः ह्रीं हृदयाय नमः ऐं शिरसे स्वाहा श्रीं शिखायै वौषट् ऐं ह्रीं श्रीं कवचाय हुं श्रीं ह्रीं ऐं नेत्रत्रयाय वौषट् ह्रीं ऐं श्रीमस्त्राय पट् भूर्भुवः सुवरोमिति दिग्बन्धः ध्यानम् श्रीविद्यां परिपूर्णमेरुशिखरे बिन्दुत्रिकोणे स्थिता वागीशादिसमस्तभूतजननीं हंसे शिवकारके कामाक्षीं करुणारसार्णवमयीं कामेश्वराङ्कस्थितां कान्तां चिन्मयकामकोटिनिलयां श्रीब्रह्मविद्यां भजे ककारा पातु शीर्षं मे एकारा पातु पालकम् ईकारा चक्षुषि पातु श्रोत्रे रक्षेतलकारकः ह्रीङ्कारा पातु नासाग्रं वक्त्रं वाग्भवसंज्ञकः हकारा पातु कण्ठा मे सकारा स्कन्ददेशकं गकारो हृदयं पातु हकारो जठरं तथा नकारो नाभिदेशन्तु ह्रीङ्कारा पातु गुह्यकां कामकोटः सदा पातु कटिदेशं ममैव तु सकारा पातु चोरु मे ककारा पातु जानुनी नकारा पातु जङ्घे मे ह्रीङ्कारा पातु कुल्पको शक्तिकूटं सदा पातु पादो रक्षतु सर्वदा मूलमन्त्रकृतं चैतत् कवचं यो पठे नरः प्रत्यकं नियतः प्रातः तस्य लोकावशं वदाः इति श्रीब्रह्मदेवकृतं ललितामूलमन्त्रकवचं सम्पूर्णम् अस्य श्रीललिता कवच स्तवरत्नमन्त्रस्य आनन्दभैरवर्षिः अमृतविराच्छन्दः श्रीमहात्रिपुरसुन्दरी ललिता पराम्बा देवता ऐं भीजं ह्रीं शक्तिः श्रीं कीलकम् श्रीललिताम्बा प्रसाद सिद्ध्यर्थे श्रीललिता कवच स्तवरत्न मंत्र जपे विनियोगः ॐ ऐं अंगुष्टाभ्यां नमः ह्रीं तर्जनीभ्यां नमः श्रीं मध्यमाभ्यां नमः श्रीं अनामिकाभ्यां नमः ह्रीं कनिष्ठिकाभ्यां नमः ऐं करतलकरपृष्ठाभ्यां नमः ह्रीं हृदयाय नमः
ऐं शिरसे स्वाहा श्रीं शिखायै वौषट् ऐं ह्रीं श्रीं कवचाय हुं श्रीं ह्रीं ऐं नेत्रत्रयाय वौषट् ह्रीं ऐं श्रीमस्त्राय पट् भूर्भुवः सुवरोमिति दिग्बन्धः ध्यानम् श्रीविद्यां परिपूर्णमेरुशिखरे बिन्दुत्रिकोणे स्थितां वागीशादिसमस्तभूतजननीं हंसे शिवकारके कामाक्षीं करुणारसार्णवमयीं कामेश्वराङ्कस्थितां कान्तां चिन्मयकामकोटिनिलयां श्रीब्रह्मविद्यां भजे ककारा पातु शीर्षं मे एकारा पातु पालकम् ईकारा चक्षुषि पातु श्रोत्रे रक्षेतलकारकः ह्रीङ्कारा पातु नासाग्रं वक्त्रं वाग्भवसंज्ञकः हकारा पातु कण्ठा मे सकारा स्कन्ददेशकं गकारो हृदयं पातु हकारो जठरं तथा नकारो नाभिदेशन्तु ह्रीङ्कारा पातु गुह्यकाम् कामकोटः सदा पातु कटिदेशं ममैव तु सकारा पातु चोरु मे ककारा पातु जानुनी नकारा पातु जङ्घे मे ह्रीङ्कारा पातु कुल्पको शक्तिकूटं सदा पातु पादो रक्षतु सर्वदा मूलमन्त्रकृतं चैतत् कवचं यो पठे नरः प्रत्यकं नियतः प्रातः तस्य लोकावशं वदाः इति श्रीब्रह्मदेवकृतं ललितामूलमन्त्रकवचं सम्पूर्णम्। अस्य श्रीललिताकवच स्तवरत्नमन्त्रस्य आनन्दभैरवर्षिः अमृतविराट्छन्दः श्रीमहात्रिपुरसुन्दरी ललिता पराम्बदेवता ऐं बीजं ह्रीं शक्तिः श्रीं कीलकम् श्रीललिताम्बाप्रसादसिद्ध्यर्थे श्रीललिताकवच स्तवरत्नमन्त्रजपे विनियोगः। ॐ ऐं अङ्गुष्ठाभ्यां नमः ह्रीं तर्जनीभ्यां नमः श्रीं मध्यमाभ्यां नमः श्रीमनामिकाभ्यां नमः ह्रीं कनिष्ठिकाभ्यां नमः ऐं करतलकरपृष्ठाभ्यां नमः ह्रीं हृदयाय नमः ऐं शिरसे स्वाहा श्रीं शिखायै वौषट् ऐं ह्रीं श्रीं कवचाय हुं श्रीं ह्रीं ऐं नेत्रत्रयाय वौषट् ह्रीं ऐं श्रीमस्त्राय पट् भूर्भुवः सुवरोमिति दिग्बन्धः। ध्यानम् श्रीविद्यां परिपूर्णमेरुशिखरे बिन्दुत्रिकोणे स्थितां वागीशादिसमस्तभूतजननीं हंसे शिवकारके कामाक्षीं करुणारसार्णवमयीं कामेश्वराङ्कस्थितां कान्तां चिन्मयकामकोटिनिलयां श्रीब्रह्मविद्यां भजे
ककार पातु शीर्षं मे एकार पातु पालकं ईकार चक्षुषि पातु श्रोत्रे रक्षेतलकारकः ह्रींकार पातु नासाग्रं वक्त्रं वाग्भवसंज्ञकः हकार पातु कंठ मे सकार स्कंददेशकं गकारो हृदयं पातु हकारो जठरं तथा नकारो नाभिदेशन्तु ह्रींकार पातु गुह्यका कामकोटः सदा पातु कटिदेशं ममैवतु सकार पातु चोरु मे ककार पातु जानुनी नकार पातु जंघे मे ह्रींकार पातु कुल्पको शक्तिकूटं सदा पातु पादो रक्षतु सर्वदा मूलमंत्रकृतं चैतत् कवचं यो पठे नरः प्रत्यकं नियता प्रातः तस्य लोकावशं वदाः इति श्री ब्रह्मदेवकृतं ललिता मूलमंत्रकवचं संपूर्णम्। अस्य श्री ललिता कवच स्तवरत्न मंत्रस्य आनंद भैरवर्षिः अमृत विराट छंदः श्री महात्रिपुर सुंदरी ललिता परांबा देवता ऐं भीजं ह्रीं शक्तिः श्रीं कीलकं श्री ललिताम्बा प्रसाद सिद्ध्यर्थे श्री ललिता कवच स्तवरत्न मंत्र जपे विनियोगः। ॐ ऐं अंगुष्ठाभ्यां नमः ह्रीं तर्जनीभ्यां नमः श्रीं मध्यमाभ्यां नमः श्रीं अनामिकाभ्यां नमः ह्रीं कनिष्ठिकाभ्यां नमः ऐं करतलकरपृष्ठाभ्यां नमः ह्रीं हृदयाय नमः ऐं शिरसे स्वाहा श्रीं शिखायै वौषट् ऐं ह्रीं श्रीं कवचाय हुं श्रीं ह्रीं ऐं नेत्रत्रयाय वौषट् ह्रीं ऐं श्रीमस्त्राय पट भूर्भुवस्सुवरोमिति दिग्बन्धः। ध्यानम् श्रीविद्यां परिपूर्णमेरुशिखरे बिन्दुत्रिकोणे स्थिता वागीशादि समस्तभूतजननीं अम्चे शिवकारके कामाक्षीं करुणारसार्णवमयीं कामेश्वराङ्कस्थितां कान्तां चिन्मयकामकोटिनिलयां श्रीब्रह्मविद्यां भजे। ककार पातु शीर्षं मे एकार पातु पालकं ईकार चक्षुषि पातु श्रोत्रे रक्षेतलकारकः ह्रींकार पातु नासाग्रं वक्त्रं वाग्भवसंज्ञकः हकार पातु कंठ मे सकार स्कंददेशकं गकारो हृदयं पातु हकारो जठरं तथा नकारो नाभिदेशन्तु ह्रींकार पातु गुह्यका कामकोटः सदा पातु कटिदेशं ममैवतु सकार पातु चोरु मे ककार पातु जानुनी नकार पातु जंघे मे
ह्रिंकारा पातु कुल्पगो शक्ति कूटम सदा पातु पादो रक्षतु सर्वदा मूल मंत्र कृतम चैतत् कवचम यो पठे नरः प्रत्यकम् नियता प्रातः तस्य लोकावशं वदाह इति श्री ब्रह्मदेवकृतं ललिता मूलमंत्रकवचं संपूर्णम्। सुंदरी विद्महे कामेश्वर्यै च धीमहि तन्नो क्लिन्ने प्रचोदयात्। ॐ घनाम्बिकायै विद्महे महातपायै धीमहि तन्नो ललिता प्रचोदयात्। ॐ त्रिपुरसुन्दरी विद्महे कामेश्वर्यै च धीमहि तन्नो क्लिन्ने प्रचोदयात्। ॐ घनाम्बिकायै विद्महे महातपायै धीमहि तन्नो ललिता प्रचोदयात्। त्रिपुरसुन्दरी विद्महे कामेश्वर्यै च धीमहि तन्नो क्लिन्ने प्रचोदयात्। ॐ घनाम्बिकायै विद्महे महातपायै धीमहि तन्नो ललिता प्रचोदयात्। त्रिपुरसुन्दरी विद्महे कामेश्वर्यै च धीमहि तन्नो क्लिन्ने प्रचोदयात्। ॐ घनाम्बिकायै विद्महे महातपायै धीमहि तन्नो ललिता प्रचोदयात्। ॐ त्रिपुरसुन्दरी विद्महे कामेश्वर्यै च धीमहि तन्नो क्लिन्ने प्रचोदयात्। ॐ
घनाम्बिकायै विद्महे महातपायै धीमहि तन्नो ललिता प्रचोदयात्। त्रिपुरसुन्दरी विद्महे कामेश्वर्यै च धीमहि तन्नो क्लिन्ने प्रचोदयात्। ॐ घनाम्बिकायै विद्महे महातपायै धीमहि तन्नो ललिता प्रचोदयात्। ॐ त्रिपुरसुन्दरी विद्महे कामेश्वर्यै च धीमहि तन्नो क्लिन्ने प्रचोदयात्। ॐ घनाम्बिकायै विद्महे महातपायै धीमहि तन्नो ललिता प्रचोदयात्। त्रिपुरसुन्दरी विद्महे कामेश्वर्यै च धीमहि तन्नो क्लिन्ने प्रचोदयात्। ॐ घनाम्बिकायै विद्महे महातपायै धीमहि तन्नो ललिता प्रचोदयात्। ॐ त्रिपुरसुन्दरी विद्महे कामेश्वर्यै च धीमहि तन्नो क्लिन्ने प्रचोदयात्। ॐ घनाम्बिकायै विद्महे महातपायै धीमहि तन्नो ललिता प्रचोदयात्। ॐ त्रिपुरसुन्दरी विद्महे कामेश्वर्यै च धीमहि तन्नो क्लिन्ने प्रचोदयात्। घनाम्बिकायै विद्महे महातपायै धीमहि तन्नो ललिता प्रचोदयात्। ॐ त्रिपुरसुन्दरी विद्महे कामेश्वर्यै च धीमहि तन्नो क्लिन्ने प्रचोदयात्। ॐ घनाम्बिकायै
महातपायै धीमहि तन्नो ललिता प्रचोदयात्। त्रिपुरसुन्दरी विद्महे कामेश्वर्यै च धीमहि तन्नो क्लिन्ने प्रचोदयात्।